अस्य पादाद्वे शीरुषे सप्तहस्तासो अस्य त्रिधा बद्धो वृषभोरोरवीति महो देवो मर्त्यागम् आविवेश सप्तहस्तश्चतुशृङ्गः सप्तजिह्वोद्विशीर्षकः त्रिपात् प्रसन्नवदनः सुखासीनः शुचिस्मितः स्वाहान्तु दक्षिणे पार्श्वे देवीं वामे स्वधां तथा बिभ्रद्दक्षिणहस्तैस्तु शक्तिमन्नं श्रुचं स्रुवं तोमरं व्यजनं वामैर्घृतपात्रं तु धारयन् मेषारूढं जटाबद्धं गौरवर्णं महोजसं धूमध्वजं लोहिताक्षं सप्तार्चिः सर्वकामदम् आत्माभिमुखमासीनमेवं ध्यायेद्धुताशनम् एष हि देवः प्रतिशोऽनुसर्वाः पूर्वो हि जातः स भूगर्भे स विजायमानः स जनिष्यमाणः प्रत्यङ्मुखा आस्तिष्ठति एह्यज्ञे प्राङ्मुखाग्ने ममाभिमुखो भवा सुमुखो भवा सुप्रसन्नो भवा वरदो भवा यथोक्तजिह्वया हविर्गृहाण చేతిలో నీళ్లు పోసం చుట్టూ తిప్పేసి